ॐ ह्रीं कालरात्रये नमः। ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदेशकृपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामये कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि। ललाटे सततं पातु तुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम। कटोपृष्ठे महेशाणी कर्णो शङ्करभामिनी। वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी। करालवदनां घोरां मुक्तकेशं चतुर्भुजां। कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां। दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोघ्राणपाणिकाम्। महामेघप्रभाश्यामां तथा चैपगर्भदारुणां। घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां। सुखप्रसन्नवदनान् स्मेरानसरोरुहाम्। एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम्। ॐ ह्रीं कालरात्रये नमः। ॐ ह्रीं कालरात्रये नमः। ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदेशकृपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामये कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि। ललाटे सततं पातु तुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम। कटोपृष्ठे महेशाणी कर्णो शङ्करभामिनी। वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी। करालवदनां घोरां मुक्तकेशं चतुर्भुजां। कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां। दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोघ्राणपाणिकाम्। महामेघप्रभाश्यामां तथा चैपगर्भदारुणां। घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां। सुखप्रसन्नवदनान् स्मेरानसरोरुहाम्। एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम्। ॐ ह्रीं कालरात्रये नमः। ॐ ह्रीं कालरात्रये नमः। ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी
कामधीशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटोपृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भदारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्रये नमः ॐ ह्रीं कालरात्रये नमः ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती कालमाता कलीदर्पघ्नी कामधीशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटोपृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भदारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्रये नमः ॐ ह्रीं कालरात्रये नमः ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती कालमाता कलीदर्पघ्नी कामधीशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं
मन्तवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटोपृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भदारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्र्यै नमः। ॐ ह्रीं कालरात्र्यै नमः। ह्रीं कालरात्रे श्रीकराली च क्लीं कल्याणी कलावती कालमाता कलीदर्पघ्नी कामधीशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्तवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटोपृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भदारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्र्यै नमः। ॐ ह्रीं कालरात्र्यै नमः। ह्रीं कालरात्रे श्रीकराली च क्लीं कल्याणी कलावती कालमाता कलीदर्पघ्नी कामधीशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्तवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु
पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटो पृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भधारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्र्यै नमः। ॐ ह्रीं कालरात्र्यै नमः। ह्रीं कालरात्रे श्रीकराली च क्लीं कल्याणी कलावती कालमाता कलीदर्पघ्नी कामधीशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्तवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटो पृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भधारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्र्यै नमः। ॐ ह्रीं कालरात्र्यै नमः। ह्रीं कालरात्रे श्रीकराली च क्लीं कल्याणी कलावती कालमाता कलीदर्पघ्नी कामधीशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्तवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटो पृष्ठे महेशाणी
कर्णो शङ्करभामिनी वर्जितानि तस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भदारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्रये नमः। ॐ ह्रीं कालरात्रये नमः। ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती कालमाता कलीदर्पगणी कामदेशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्तवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटो पृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि तस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भदारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्रये नमः। ॐ ह्रीं कालरात्रये नमः। ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती कालमाता कलीदर्पगणी कामदेशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्तवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटो पृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि तस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी
सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भदारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्र्यै नमः। ॐ ह्रीं कालरात्र्यै नमः। ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती कालमाता कलीदर्पघ्नी कामदेशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटोपृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकां महामेघप्रभाश्यामां तथा चैपगर्भदारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम् ॐ ह्रीं कालरात्र्यै नमः। ॐ ह्रीं कालरात्र्यै नमः। ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती कालमाता कलीदर्पघ्नी कामदेशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटोपृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग
वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकाम् महामेघप्रभाश्यामां तथा चैपगर्भधारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम्। ॐ ह्रीं कालरात्रये नमः। ॐ ह्रीं कालरात्रये नमः। ह्रीं कालरात्रे श्रीकराले च क्लीं कल्याणी कलावती कालमाता कलीदर्पघ्नी कामधीशकृपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलानतिर्नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्तवर्णेन कालकण्टकघातिनी कृपामये कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादो श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटोपृष्ठे महेशाणी कर्णो शङ्करभामिनी वर्जितानि यतस्थानि यानि च कवचेन हि तानि सर्वान् मे देवी सन्ततं पातु स्तम्भिनी करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युदात्मा विभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोघ्राणपाणिकाम् महामेघप्रभाश्यामां तथा चैपगर्भधारुणां घोरदंष्ट्राकरालास्यां पिन्नोतनपयोधरां सुखप्रसन्नवदनान् स्मेरानसरोरुहाम् एवं सञ्चयतेत्कालरात्रिं सर्वकामसमृद्ध्यताम्। ॐ ह्रीं कालरात्रये नमः।